ओम श्री गणेशाय नमः। श्री सनये नमः। अथ दशरथकृत शनि स्तोत्रम्। ओम नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांशदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट नमोऽस्तु ते। नमस्ते कोटिराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसादं कुरु मे सौरे वारदो भव भास्करे एवं स्तुस्तदा शौरिर्गृहराजो महाबलः। दशरथ उवाच प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित्। अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित्। ॐ श्री शनये नमः इति शनिस्तोत्रम्। श्रीराहवे नमः। अथ राहुस्तोत्रम्। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्ज्वाली भयानकः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली। भुजगे संस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमां रय्यां शिशिजां माशसु स्थितां नीलगन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् धन्वन्त्रेण वजुह्याद्य वदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत शौर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालस्य गदान्वेनाश्रयाखिलान्। स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे।
इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतां मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। ॐ श्रीराहवे नमः इति राहुस्तोत्रम्। श्रीकेतवे नमः। अथ केतुग्रहस्तोत्रम्। गौतम उवाच ॐ मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठं कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीडगः एकादशस्तु श्रीकण्ठ द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवनाशकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रम्। केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्माष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यानं केतुं वरप्रदं ब्राह्मणं क्षत्रियं शान्तं पूजयित्वा कुटुम्बिनां। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। श्रीपरमात्मने नमः इति श्रीकेतुस्तोत्र। श्रीशनये नमः। अथ दशरथकृत शनिस्तोत्रम्। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांशदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट नमोऽस्तु ते। नमस्ते कोटिराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः।
ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वारदो भव भास्करे एवं स्तुस्तदा शौरिर्गृहराजो महाबलः दशरथ उवाच प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित् अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित् ॐ श्री शनये नमः इति शनिस्तोत्रम् श्रीराहवे नमः। अथ राहुस्तोत्रम् काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विसज्ज्वाली भयानकः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे संस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रय्यां शिशिजां माशसुस्थितां नीलगन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् धन्वन्त्रेण वजुह्याद्य वदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहो करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतशौर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालस्य गदान्वेनाश्रयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतां मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः ॐ श्रीराहवे नमः इति राहुस्तोत्रम् श्रीकेतवे नमः। अथ केतुग्रहस्तोत्रम् गौतम उवाच ॐ मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठं कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा
नवमः कृत्तकण्ठश्च दशमः नरपीडगः एकादशस्तु श्रीकण्ठ द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवनाशकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्माष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यानं केतुं वरप्रदं ब्राह्मणं क्षत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। श्रीपरमात्मने नमः। इति श्री केतुस्तोत्र। श्रीशनये नमः। अथ दशरथकृत शनिस्तोत्रम्। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांशदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटिराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसादं कुरु मे सौरे वारदो भव भास्करे। एवं स्तुस्तदा शौरिर्गृहराजो महाबलः। दशरथ उवाच प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित्। अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित्। ॐ श्री शनये नमः। इति शनिस्तोत्रम्। श्रीराहवे नमः। अथ राहुस्तोत्रम्। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं। सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्ज्वाली भयानकः
सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगे संस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां नय्यां शिशिजां माशसु स्थितां नीलगन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् तन्मन्त्रेण वजुह्याद्य वदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतशौर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालस्य गदान्वेनाश्रयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतां मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः ॐ श्रीराहवे नमः इति राहुस्तोत्रम् श्रीकेतवे नमः अथ केतुग्रहस्तोत्रम् गौतम उवाच ॐ मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमं सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद् गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठं कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीडगः एकादशस्तु श्रीकण्ठ द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवनाशकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्माष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यानं केतुं वरप्रदं ब्राह्मणं क्षत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् श्रीपरमात्मने नमः इति श्री
केतुस्तोत्र श्रीशनये नमः। अथ दशरथकृत शनिस्तोत्रम्। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांशदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटिराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसादं कुरु मे सौरे वारदो भव भास्करे एवं स्तुस्तदा शौरिर्गृहराजो महाबलः। दशरथ उवाच प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष्य पीडा देया न कस्यचित्। अद्य प्रभृति पिङ्गाक्ष्य पीडा देया न कस्यचित्। ॐ श्री शनये नमः इति शनिस्तोत्रम्। श्रीराहवे नमः। अथ राहुस्तोत्रम्। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विसज्ज्वाली भयानकः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली। भुजगे संस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमां रय्यां शिशिजां माशुस्थितां नीलगन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् धन्वन्त्रेण वजुह्याद्य वदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकं। सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतशौर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालस्य गदान्वेनाश्रयाखिलान्। स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः
दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतां मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। ॐ श्रीराहवे नमः इति राहुस्तोत्रम्। श्रीकेतवे नमः। अथ केतुग्रहस्तोत्रम्। गौतम उवाच ॐ मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठं कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीडगः एकादशस्तु श्रीकण्ठ द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवनाशकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रम्। केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्माष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यानं केतुं वरप्रदं ब्राह्मणं क्षत्रियं शान्तं पूजयित्वा कुटुम्बिनां। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। श्रीपरमात्मने नमः इति श्रीकेतुस्तोत्र। श्रीशनये नमः। अथ दशरथकृत शनिस्तोत्रम्। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांशदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट नमोऽस्तु ते। नमस्ते कोटिराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टेः नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु
कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसादं कुरु मे सौरे वारदो भव भास्करे एवं स्तुस्तदा शौरिर्गृहराजो महाबलः दशरथ उवाच प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम् अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित् अद्य प्रभृति पिङ्गाक्ष्य पीडादेया न कस्यचित् ॐ श्री शनये नमः इति शनिस्तोत्रम् श्रीराहवे नमः। अथ राहुस्तोत्रम् काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विसज्ज्वाली भयानकः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे संस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां नय्यां शिशिजां माशसुस्थितां नीलगन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् तन्मन्त्रेण वजुह्याद्य वदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् गृहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहो करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालस्य गदान्वेनाश्रयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतां मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः ॐ श्रीराहवे नमः इति राहुस्तोत्रम् श्रीकेतवे नमः। अथ केतुग्रहस्तोत्रम् गौतम उवाच ॐ मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठं कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च
दशमः नरपीडगः एकादशस्तु श्रीकण्ठ द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवनाशकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्माष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यानं केतुं वरप्रदं ब्राह्मणं क्षत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः शातस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। श्रीपरमात्मने नमः इति श्री केतुस्तोत्रम्।